ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः ॐ स्तम्भे घट्टयदो हिरण्यकशिपो कर्णौ समाचूर्णयन्नाकूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवा श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्बः कश्चन सम्बपादचलितोऽप्यं भोजभूर्विष्टरात् दैत्ये दिक्षु महासम्भ्रम्भिणि स्तम्भत सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं किम् किं भीषणमेतद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोऽग्ररोमविगसद्वर्ष्मा समाजृम्भदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्दा दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणि स्तम्भद सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं किं भीषणमेत व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोऽघ्ररोमविगसद्वर्ष्मा समाजृम्भता तप् स्वर्णसवर्णघूर्णदधिरूक्षाक्षं सडाकेसरप्रोत्कम् वप्रनिकुम्बिदाम्बरमहो जीयातवेदं बभू व्यातव्याप्तमहाधरीसखमुखं गड्गोग्रवल्गन्महाजिह्वानिर्घमदृश्यमानसुमहादंष्ट्रायुगोडामरम् उत्सर्पध्वलिभङ्गभीषणहनु ह्रस्वस्तवीयस्तरग्रीवम्पीवरदोषतोद्गतनक व्योमो स्पर्धालु व्योमोलङ्घिघनाखनोपमघनप्रध्वाननिर्धाविदस्पर्धालुप्रखरं नमामि भवद स्तन्नारसिंहं वपु नूनं विष्णुरयं निहम्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्दमदृता दोर्भ्यां प्रदुभ्या ममुं वीरो निर्घलितोऽध्घबलकौ गृह्णन् विजित्रस्रमान् व्यावृण्वन् पुनरापपातभुवन ग्रासोद्यतं त्वामहो भ्राम्यन्दं दिदिजातमं पुनरभिप्रोद्गृह्य दोर्भ्यां जवात् द्वारे दोरुयुगे निपात्य नखरान् व्युत्काय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगळद्रक्ताम्बुबद्धोत्सवम्

व्यालोलशैलोत्करं प्रोत्सर्पत्कचरं चराचरमहो दुस्तामवस्तां ददौ तावन्मांसवपाकराळवपुषं घोरान्ध्रमालादरं त्वां मध्ये सभमिद्धरोषमुषितं दुर्वार अभ्येतुं न शशाककोऽपि भुवने दूरे स्थिताभिरव सर्वे शर्वविरिञ्जवासवमुख प्रत्येकमस्तोषता भूयोऽप्यक्षतरोषधां निभवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुल शान्दस्त्वं करमस्य मूर्निसमता स्तोत्रैरतोद्घायतस्तस्या कामधियोऽपि ते लोकाय चानुग्रहम् एवं नाटीतरौद्रचेष्टिधविभो श्रीतापनीयाभितश्रुत्यन्दस्फुटगीतसर्वमहिमन्नत्यन्तशुद्धा कृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोलङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपदे सर्वा पाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्दा गो